ஸ்ரீ குருபியோ நமக அனைவருக்கும் நமஸ்காரம் இன்று பிரதோஷம் இன்று சிவ பூஜை செய்வதும் சிவாலயம் சென்று சிவ தரிசனம் செய்வதும் மேலும் மந்திரங்கள் பாராயணம் செய்து வழிபடுவதும் அருளை எத்தகைய தோஷங்களையும் பாபங்களையும் நீக்கும் நன்மைகளை பெருக்கும் அனைத்து விதமான செல்வங்களும் கிடைக்கும் இந்த தினத்தில் நாம் மிக அரிதான அதிசக்தி வாய்ந்த ஆதிசங்கரர் இயற்றிய ஸ்ரீ சிவகேசாதி பாதாந்த வர்ணன ஸ்தோத்திரம் பாராயணம் செய்யலாம் இது பாதம் வரை ஒவ்வொரு அங்கமாக வர்ணிப்பதையே சொல்லப்படுது இதை சொல்வதால் ஒருவரது தீ வினைகள் அழியும் அனைத்து செல்வங்களும் வந்து சேரும் சர்வ மங்களங்களையும் தரக்கூடியது இந்த தினத்தில் நாம் அதை பாராயணம் செய்து பலன் பெறுவோம் ஸ்ரீ சிவ கேஷாதி பாதாந்த வர்ணன ஸ்தோத்ரம் தேயூர் ராஜ நிறைய प्रांशुस्तम्भाः पिशङ्गाः तुलितपरिणता रक्तशाली लतावः दुर्वारापत्तिगर्तश्रित निखिलजनोत्तारणे रज्जुभूताः घोरा गोर्वीरुहाली दहनशिकिशिकाः शर्मशार्वाकपर्दाः कुर्वन् निर्वाण मार्गप्रगम परिलसरूप्य सोपान शङ्का पुराणां त्रयविजयकृतस्पष्टरेखायमाणम् अव्यादव्याजमुच्चैः अलिकहिमदरादित्यकान्तस्त्रिदोत्य जाह्नव्याबं मृडानि कमितुरुडुपरु वस्त्रिपुण्ड्रम् कृद् गौरी प्रसादानति समयपदाङ्गुष्ट सङ्क्रान्तलाक्षा बिन्दुस्पर्दि स्मरारेः स्फटिकमणिदृशन्मग्नमाणिक्यशोभम् मुद्युद्य दिव्यसिन्धोः पतितशपरिका कारिवो मास्तकं स्तात् दस्तोकापत्तिकृत्यै हुतवः कणिका मोक्षरूक्षं सदाक्षी भूत्यै दृग्भूतयो स्याद्द किम किमरुग्बिम्बयोस्निग्धवर्णः दैत्यौगध्वं सशंसि स्फुट इव परिवेशावशेषो विभाति सर्गस्थित्यन्तवृत्तिर्मयि समुपगतेतीव निर्वृत्तगर्वम् शर्वाणि भर्तुरुच्चैः युगलमत ददद्विभ्रमं तद्ब्रुवोर्वः युग्मे रुग्मां जपिङ्गे ग्रह इव पिहिते द्राग्ययोः प्राग् दुःखित्रा शैलस्य द्वान्तनीलाम्बर रचित बृहत् कञ्चुको ब्रूत् तेत्रे नेत्रे पवित्रे त्रिदश वरगटामित्रजैत्रोग्रशस्त्रे नेत्रे नेत्रे भवेताम् द्रुतमिह भवतामिन्द्रियाश्वानियन्तुम् चण्डी वक्त्रार्पणे चोः तदनु भगवतः पाण्डुरुक्पाण्डुगण्ड प्रोद्यत् कण्डुं विनेतुं वितनुतैवये रत्नकोणैर्विदृष्टिम् चण्डार्चिर्मभे सततनत जन ध्वान्तखण्डातिशौण्डे चाण्डी शेते श्रियेस्ताम् अधिकमवनता कण्डले कुण्डले वः कट्वाङ्गोदग्रपाणेः स्फुटविकटपुटो स्पुटविकटपुटो रन्ध्र प्रवेश प्रेप्सुदन् चत्पणोरुष्व सदति धवला हीन्द्र ददानः कम्रवक्त्राम्बुरो हपरिलसत्कर्णिकाकारशोभः शश्वत्राणाय दलमति विमलो तुङ्गकोणः स गोणः कृध्यत्यद्धाययोः स्वां लक्षयन्ति भर्त्रे स्पर्धाति निग्ना मुखुरितरवधू शङ्कया शैलकन्या युष्मांस्तौ शश्वदुच्चैः अबहुलदशमी दशमी शर्वरी शातिशुभ्रौ अव्यास्तां दिव्य सिन्धोः कमितुरवणमल्लोकपालौ का कपोलौ यो बासा वात्युपान्तस्थित इव निभृतं कौस्तुभो द्रष्टुमिच्छन् सोतस्नेहान्नितान्तं गलगतगरलं पत्युरुचैः पशूनाम् प्रोद्यत्प्रेम्णाय माद्रा पिबति गिरिसुता सम्पद सातिरेका लोका शोणीकृतान्ता यदर सोदरो वो वदनशशदरादुद्गलचारुवाणी पीयु शाम्भः प्रवाह प्रसर परिलसत्पेण देयात्सादन्तपङ्क्तिः द्युत्या दीप्तेन्दुकुन्दच्च विरमलतर प्रोन्नता ग्रामुदम्बः गनसमयो दुष्टमे गौ गघोषम् स्फूर्जद्वाद्युत्थितोरुद्वणितमपि परब्रह्मभूतो गभीरः सुव्यक्तो व्यक् मूर्तेः प्रकटितकरणः प्राणनाथस्य सत्याः प्रीत्या वस्संविदत्यात् पलविकलमलं जन्मनादः सनादः त्रिलोकी लसति परिलसत्वेन बिन्दवर्णवान्तर् व्यामग्ने पूरप्रसारः पीनात्मा दंत बाविहि ृषमहकारातिभीमः सदेष्टा पुष्टां तुष्टिं कृशीष्ट स्फुटमिह भवता मट्टः सोष्टमूर्तेः सद्यो जाताक्यमाप्यम् यदु विमलमुदग्वर्ति यद्वामदेवम् नाम्ना हेम्ना सदृक्षम् यत् यद्बालार्कप्रभं तत् पूर्वमीशानसंयम् पूर्वमीशानसम्यम् यद् दिव्यम् तानि शम्भोः आत्मप्रेम्णो भवान्याः स्वयमिव रचिता सादरं सां वणन्या मश्या तिस्रस् सुनीला जननि बगररेखा समाभाति यस्याम् आकल्पानल्पभासा भृषरुचिरतरा कम्बुकल्पाम्बिकायाः पत्युः सात्यन्तमन्तर्विलसतु सततम् मन्तराकन्दरावः वक्त्रेन्दोर्दन्तलक्ष्म्याः चिरमदरमः कौस्तुभस्याप्युपान्ते सोता प्रार्थयन् यः स्थितिमचलभुवे वारयन्त्यै निवेशम् प्रायुङ्क्ते वाशिषो यः प्रतिपदममृतत्वे स्थितः कालशत्रोः कालं कुर्वन् गलम्बः हृदयमयमलं क्षालये कालकूटः प्रौढप्रेमाकुलायाः दृढतरपरिरम्भेषु पर्वेन्दुमुख्याः पार्वत्या शारु चामीकरवलयपदैरङ्कितं कान्तिशाली रङ्गन्नागाङ्गदाड्यम् सततमविहितं कर्म निर्मूलयेतत् दोर्मूलम् निर्मलं यत् दृति दुरितमपास्यार्जितम् दूर्जटेर्वः कण्ठाश्लेषार्थमाप्ता दिव इव कमितुः स्वर्ग सिन्धो क्रान्त्यै संसार सिन्धोः स्फटिकमणिमहा सङ्क्रमाकार दीर्घाः तिर्यग्विष्कम्बभूताः त्रिभुवनवसतेर्भिन्न दैत्ये बाहावस्ताहरस्य द्रुतमिह निवकान्नकसां संहरन्तु वक्षो स्मरबरविन मदक्षजाक्षीणवक्षो जान्तर् निक्षिप्त शुम्बन् मलय ज मिलितो वासिब स्मोक्षितम् यत् शश्वदेनः स्फटिकमणिशिलामण्डलाभं क्षिणोतु मुक्ता मुक्ते विचित्राकुलवलिलहरी जालशालिन्य वाञ्छन् नाभ्यावर्ते विलोलद्भुजगवरयुते कालशत्रोर्विशाले युष्मच्चित्तत्रिधामा प्रतिनवरुचिरे मन्दिरे कान्तिलक्ष्म्याः श्वेतां शीतां शुगौरे चिरतरमुदर क्षीरसिन्धौ सलीलं वैयाग्री यत्र कृत्तिः स्फुरति सान्द्रावश्याय मिश्रा वृता नीलजीमूतमाला आबद्धा कीन्द्र शैलजा क्रीडभूमिः तद्वो निःश्रेयसे स्या जगणमतिगणम् बालशीतांशुमौलेः पुष्टावष्टम्बभूतौ पृथुतरजगणस्यापि नित्यं त्रिलोक्याः सम्यग् वृत्तौ सुरेन्द्रद्विरदवरकरोदारकान्तिं ददाणौ सारावूरु पुरारेः प्रसभमरिगटागस्मरौ भस्मशुभ्रौ भक्तैरत्यार्द्रचित्तैरधिकमवनतौ वाताम् आनन्दायेन्दुकान्तो फलरचितसमुद्गायिते ये मुनीनां चित्तादर्शं निदातुं विदधति चरणे ताण्डवा कुञ्चनानि काञ्ची भोगीन्द्रमूर्नाम् प्रतिमुहुरुपदानायमानि क्षणं ते कान्ते स्तामन्तकारेः द्युतिविजितसुधाबाणुनी जानुनी वः मञ्जीरीभूतभोगि प्रवरगणपना द्युतिकिसलयिते स्तूयमाणे द्युसद्भिः त्यौ विभ्रमम्बः स्फटिकमणिबृहद्दण्डवद्वासिते ये जङ्गे शङ्केन्दुशुभ्रे वृषमिह भवताम् मानसे शूलपाणिः अस्तोकस्तोमशस्त्रैः अपचितिममलां भूरिभावोपहारैः कुर्वद्भिः सर्वदोचै सततमभिवृतौ ब्रह्म वि देवलाद्यैः सम्यक् सम्पूज्यमानाविहकृति सरसि वाणिशं युष्मदीये शर्वस्य क्रीडतान्तौ प्रपद वरबृहत् कच्छ पावच्च बासौ वक्त्रम् प्रणुन् प्राणम् प्राक्रोशयन् प्राङ् निजमचलवरम् चालयन्तम् दशास्य पादाङ्गुल्यो दिशन्तु द्रुतमयुगदृशः कल्मषप्लोषकल्याः कल्याणम् पुल्ल वः

तारकाणां नितान्तं नीलग्रीवस्य पादाम्बुरुखविलसिता सानकाली सुकम्बः सत्या सत्या सविदगते ये विकासं ददाते स्वान्ते स्वान्ते लभन्ते श्रियमिह सरसे वामरा ददानाः लोलं लोलम्बकाण कुलमिव सुधियां सेवते ये सदास्तां भूत्यै भूत्यै न पाणिः विमलतररुचस्ते पदाम्बोरुकेवः येषां रागादिदोषाक्षतमतियतयो यान्ति मुक्तिं प्रसादात् ह्ये वा नम्रात्ममूर्तिर्दिुसदृशि परिषण्मुर्निशेषायमाणाः श्रीकण्ठस्यरुणोद्य चरणसरसि जातितास्ते बवाक्याः पारा वाराचिरम्बः परागाः भूम्ना यस्यास्तसीम्ना भुवनमनुसृतं यत् परं दाम दाम्ना साम्ना माम्नाय तत्त्वं यदपि च परमं यद्गुणातीतमाद्यं यच्चाम्होहन्निरीहं गहनमिति मुहुः मा केशं तन्महोमे मकितमकरकर्मोकरोगं निहन्तु इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीशिवकेशादिपादान्तवर्णनस्तोत्रम् सम्पूर्णं श्रीगुरुभ्यो नमः மிக அரிதான சக்தி வாய்ந்த ஸ்தோத்திரம் இதை இந்த தினத்தில் நாம் பாராயணம் செய்து பலன் பெறுவோம் நல்லதை நடக்கும் நமஸ்காரம்